ओम हम भूर्भुवस्व यजमानमाले आदौ स्वस्ति मंत्रेण तिलकं गृह्णातः। ओम हम स्वस्ति नः इंद्रो वृधश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नष्टारिष्टो अरिष्टनेमि स्वस्ति नो बृहस्पतिं ददातु। ओम ज्योः शान्तिरन्तरिक्षगो शान्ति पृथ्वी शान्तिरापः शान्तिरोपदय शान्ति विश्वे देवा शान्ति ब्रह्म शान्तिः सर्वगो शान्ति शान्तिदेव शान्तिः। ॐ भद्रं कर्णेभिः शृणुयाम देवा भद्रं वक्षेमाक्षमित्राः स्थिरैरङ्गे स्तुष्टुवागुंसस्तनूः वीर्यसेवहि देवहितं जदायुः शतमिन्दुरो शन्ति देवा चत्राक्षो पितरो भवन्ति मानु यजमानशारीरिकतायुगन्धिहो देवादं प्रतिदेवतं प्रियतात्मनं मः। ओम हम भूर्भुवस्व देवं प्रियतात्मनं नमस्कारार्थे नमस्करोमि। हाथમાં ફૂલ ચોકર રાખો જે જે ભગવાનના નામ લો તેમને નમસ્કાર કરી જવાના। સર્વપ્રથમ શ્રીમન મહાગણાધિપતિએ નમઃ। તમારા ઈષ્ટદેવ હોય એને નમસ્કાર કરી જવાના। ઈષ્ટ દેવતાભ્યો નમઃ। અહીંયા સ્થાનમાં બિરાજમાન સભી દેવતાઓ દેવી દેવતાઓને નમસ્કાર કરી જવાના। સ્થાન દેવતાભ્યો નમઃ। મુંબઈની અંદર જેટલા દેવી દેવતાઓ છે બધાને નમસ્કાર કરી જવાના। ગ્રામ દેવતાભ્યો નમઃ। તમારા કુળદેવમાને નમસ્કાર કરી જવાના। આત્મનઃ કુલદેવતાભ્યો નમઃ। उमा महेश्वराभ्यां नमः। शशि पुरंदराभ्यां नमः। सर्वेभ्यो देवेभ्यो नमः। सर्वेभ्यो ब्राह्मणेभ्यो नमः। मन में ओम गम गणपतिनो जप करवानो। ओम हम सुमुखे कदंतं च कपिलो गजकर्णक लंबोदर च वित्तो विघ्ननाथो विनायक धूम्रकेतुर्गणाध्यक्षो बालचंद्रो गजानन द्वादशेतानि नामानि या पठे शृणुयादपि विद्यारंभ विवाहे च प्रवेशे निर्गमे तथा संग्रामे संकटे चैव विघ्नस्तस्य न जायते। शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नं वदनं ध्यायेत् सर्वविघ्नोपशान्तये। अभिषिद्ध्यार्थसिद्ध्यर्थं पूजितो यः सुरासुरे सर्वविघ्नहर तस्मै गणाधिपतये नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोस्तुते। विनायकं गुरुर्भानु ब्रह्मा विष्णु महेश्वरं सरस्वतीं प्रणम्यादो सर्वकार्यार्थ सिद्धये। बोलवन मम सर्व कार्य सिद्धयेत मनोरथ सिद्धयेत सिद्धयेत सिद्धयेत। गणपति बापा ने प्रार्थना करवानी कि गणपति बापा हमारा बधा ज कार्य विघ्नपूर्वक तुम्हारा आशीर्वाद थी हमारा फलदायी बने। तुम्हारा आशीर्वाद सदाय माटे राखो। हमारा बधा ज कार्य ने सिद्ध करवा वाला बनजो। गणपति श्रीमन महागणाधिपति नमः। सर्व कार्यार्थ सिद्धयेत। पानी ની ચમચી કરી દેવાની। તમારે તેમ નાટક अथ संकल्पितं ओम हम विष्णुर्विष्णुर्विष्णुः श्रीमद्भगवद्पुरुषस्य विष्णुरागस्य अथ ब्रह्मणवादित्यादिते परादेशे श्वेतवारः कल्पे वैवस्मान्तरेष्ट्यामतिथे कलियुगे कलिकुञ्जरणे भूलोके भारतवर्षे भारतखण्डे जम्मूयामद्वीपे आर्यावर्तमानगत ब्रह्मणवारदेशे श्रीरामक्षेत्रे परशुरामक्षेत्रे महाराष्ट्रराज्यं परः मुंबई नगरे स्थितः मलाड उपनगरे स्थित शान पश्चिम पूर्व दिशभाग क्षेत्रक्षयाम क्षेत्रे बोधवास्त्रयाम शुभकृतिनाम स्वत्रयाणम उत्तरायणे शिशिराम ऋतुयाम मांगल्यप्रद मासतम मास पौष मास कृष्ण पक्षयाम तृतीयामतिक्रवा श्रेष्ठांगत रवि वासरे यथा वर्तमान नक्षत्रे योग कर्ण लग्न मुहूर्त समवाये एवं ग्रह गण विशिष्टयाम शुभ पुण्यतिथो। तमारु गोत्र भृगु गोत्रोत्पन्नः श्री यजमानस्य नाम तमारा पप्पाનું નામ લેજો। તેનઃ આત્મજઃ તમારું નામ લેજો। તેનઃ સભાર્ય બેનું નામ લેજો। સહ પત્નીકો ઘરમાં જેટલા પરિવાર હોય સભ્યના બધાના નામ લેજો। અખિલ પરિવારસ્ય કુંભસ્ય बोलवानु मम आत्मन श्रुति समृति पुराणोक्त वेदोक्त शास्त्रोक्त पुण्यफल प्राप्ति अर्थं तथा च मम द्वारा कायिक वांशिक सांसारिक
अस्पर्शा अस्पर्श अभुक्ता अभुक्त अलह्या अलह्य सर्व दोष निवारण अर्थे एवं मम गृहे सुख शांति समृद्धि ऐश्वर्य प्राप्ति अर्थम तथा च मम गृहे दश विध शुभ लक्ष्मी प्राप्ति अर्थम अप्राप्य लक्ष्मी प्राप्ति अर्थम तथा च मम व्यापारे उद्योगे दिन प्रतिदिन उत्तरोत्तर प्रगति अर्थे एवं मम संताने सर्व रोग भय दोष निवारण अर्थम एवं मम संताने मम संताने उत्पन्ने ही सर्व रोग भय शत्रु विनाशन अर्थे एवं मम संताने व्यापारे उद्योगे दिन प्रतिदिन उत्तरोत्तर प्रगति अर्थम एवं मम संतान विवाह निमित्तां रवि रांदल कृपा प्रसन्नता प्राप्ति अर्थम एवं सर्व मनोकामना सिद्धि अर्थम पूजन अर्चन करिष्ये। તમારી જે પણ કાંઈ મનની ઈચ્છા હોય એ ભૂલી જવાની, માતાજીને પ્રાર્થના કરવાની કે મારા સંતાનને વિવાહમાં કોઈ પણ વિઘ્ન ના આવે અને એનું જીવન દાંપત્ય સુખ અને શાંતિપૂર્વક રહે અને બધા જ સુખ શાંતિપૂર્વક રહે. મનની જે પણ કાંઈ ઈચ્છા હોય પ્રાર્થના કરવાની, માતાજીને પ્રાર્થના કરવાની, અમારી જે પણ કાંઈ ઈચ્છા હોય બોલી જવાની, પછી સંતોષ જે બતાવી દેવાની. तन्मे मनः शिव संकल्पम अस्तु हो। आ आपने किरो संकल्प, संकल्प એટલે એગ્રીમેન્ટ આપી પાસે સંસ્કૃતમાં બધું બોલો એડ્રેસ, તમારું પૂરું નામ, કોણ કરે છે, કોણ કરાવે છે, એ સ્થાન કે છે, આપણે શું શું માંગ્યું એ બી તમને ખ્યાલ આવી ગયો. હાથમાં ચુકાર આપી सूर्यनारायण ने दीपनारायण ने नमस्कार कर जावाना. ओम हम आदित्य भानुर्विक्रमीरावजं छायामार्कण्डं भूतं तं नमामि. बृहस्पतिन्द्रमुखार्थं प्रतिदेवं वेदात्मनं मम शुभं करोतु कल्याणं आरोग्यं धनसम्पदं शत्रुबुद्धिं विनाशाय दीपज्योतिर्नमोस्तुते. भूर्भुवस्वधिपतिदेवताभ्यो नमस्कारार्थे ध्यायामि चिन्तयामि ज्ञानार्थे आवनार्थे पुष्पाणि समर्पयामि. इत्यादि पाठ पंद्रह અને દીપ ચાલુ. नमस्कार करिए. द्विपद देवताभ्यो नमस्कारार्थे ध्यायामि चिन्तयामि ज्ञानार्थे नमस्कारान् समर्पयामि. उत्तर दिशाની અંદર ભૈરવ દાદાને નમસ્કાર કર્યા જાજો. ઓમ હમ દિશદંત મહાકાય કલ્પાંતે જનોપવા ભૈરવાય નમસ્તોભ્યમ અનુજ્ઞાતાતુ મંગલમ. ભૂર્ભુવસ્વ ભૈરવાય નમસ્કારાર્थे નમસ્કારાन् સમર્પયામિ. દક્ષિણ દિશાની અંદર હનુમાનજી મહારાજને નમસ્કાર કરી જાજો. ઓમ હમ મનોજજં વામ ऋततुल्यवेगं जितेन्द्रियं बोधिमतां वरिष्ठं वातात्मजं वानरयुक्तमुख्यं श्रीरामदूतं शरणं प्रपद्ये. ओम हरिं हनुमन्ताय वैबन्धनाय शुभं कुरुपुरुषस्वानमस्ते. देवताभ्यो नमस्कारार्थे ध्यायामि चिन्तयामि ज्ञानार्थे नमस्कारान् समर्पयामि.
पृथ्वी माता ने नमस्कार कर जातो ओम हम पृथ्वी चयम दूतम लोका देवी तम विष्णुनारदा त्वं चंदारण मा देवी पवित्रं तो आसनं मां भूर्भुवस्व पृथ्वी नमस्कारार्थे नमस्करोमि देवं एतात्मनम् अथापरं पूजनं परिकल्पयामि देवं एतात्मनम् वरुण देवताभ्यो नमस्कारार्थे ध्यायामि चिंतयामि कोई भी पूजा करवी હોય ને તો આપણે બધા જ તીર્થોની જળ જોઈએ અને આપણે જઈએ તો એ પોસિબલ નથી એટલે પહેલાના ઋષિઓ મુનિએ શાસ્ત્રમાં કીધું હતું કે કોઈ કાંઈ જળ લેવા જવાનું એટલે એનો બી મંત્ર છે અહીંયા આપણે સૂર્યનારાયણને પ્રાર્થના કરવાની કે સૂર્યનારાયણ તમારા કિરણો છે એ બધા તીર્થો પર પડતા હોય ને એ કિરણો દ્વારા અમારા આ કળશમાં જળ આવે ओम हम जयवालं प्रतिहारार्थं पार्थं गुणाक्षं सौभाग्यं देवं च पितृराक्षनाथायं च सर्वे देवानां नमस्कारं वरुणाय नमस्कारार्थे ध्यायामि चिन्तयामि ध्यानार्थे पावनार्थे अक्षतानि समर्पयामि वरुणाय नमस्कारार्थे देवं चेतात्मनं कलशनि चारों दिशों में चांदा कर जाओ ओम हम पूर्वे ऋग्वेदाय नमः ऋग्वेदं पूजयामि दक्षिणे यजुर्वेदाय नमः यजुर्वेदं पूजयामि पश्चिमे सामवेदाय नमः सामवेदं पूजयामि उत्तरे अथर्ववेदाय नमः अथर्ववेदं पूजयामि कलशनि अंदर चांद चाटी देवानो ओम हम मध्ये वरुणाय नमः वरुणं संपूजयामि सकलोपचारार्थे लाभार्थे गंधक पुष्पाणि समर्पयामि देवं पितात्मनं सच्चारार्थे प्रतिगृह्णामि गंधक पुष्पाणि समर्पयामि देवं केतात्मनं आगे हाथ तक रखवानो ओम हम कलशे मुखे कंडे विष्णु विद्यासेवनं यावक्षं सुवदतं शानाथायं च जीवितानं तिहारं वृणाय समुक्षार्थं प्रतिगृह्णामि समुद्यालं मा धनुमुद्राय धनुमुद्यामि सच्चारार्थे लाभार्थं सत्त्वेन संरक्षेतः रासमुद्रं लक्षमुद्रायं प्रदर्शयेतः આવી રીતે કળશ પર રાખવાનો ધન્યવાદ નીચે બિલકુલ લેફ્ટ કળશની પર રાખો ओम वम वरुणाय नमः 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 वम वरुणाय नमो नमः नित्रकुच्चसमक्षतं माले ओम हम समिदेवानां देवं केतात नमस्तुः ओम हम अपवित्रं पवित्रो वा सर्वावस्थांगतो पिवा यस्मरे कुंडलेकाक्षं सहभायन तरश्रुतिः एवं प्रेतात्मनः पाणी चमची કરી રાખો अनेनः कृतेन देवादिपुनः गजानन गणपति प्रियता नमस्कारार्थे ध्यायामि चिन्तयामि देवं प्रेततां पूजनं अहं करिष्ये देवं प्रेतात्मनं गणपति बाप्पाने नमस्कार કરી જવાના ओम अहं विघ्नेश्वराय वरदाय सुरप्रियाय लंबोदराय सकलाय जगद्धिताय नागाननाय सत्यज्ञविभूषिताय गौरीसुताय गणनाथ नमो नमस्ते ओम हम भूर्भुवस्व श्रीमन्महागणाधिपते नमस्कारार्थे ध्यायामि चिन्तयामि ध्यानार्थे नमस्कारान् समर्पयामि ध्यानार्थे देवादिपितृवन्दनम् आवनार्थे अक्षताङ्गं प्रतिगृह्णामि सम्पादयामि ओम हम गणानन्त्वा गणपतिं हवामहे प्रियानन्त्वा प्रियपतिं हवामहे निधीनन्त्वा निधिपतिं हवामहे वसो मम आहं जामि गर्भ आत्मसजासि गर्भतं ओम ह्रीं गणपति नमः आवनार्थे अक्षतानि समर्पयामि देवं चेतात्मनं स्नानशालायै विभाजनं गणपति बाप्पा एवा એને આસન આપવાનું છે ओम हम सिंहासनं कनकरत्नं मणिप्रभास्वानं छत्रादीनं चारणं च तोरणादयं कमाक्षं बालाकनकाम्बरं सं ओ विश्वनाथं मनस्वेतम् आसनार्थं प्रतिगृह्यं परमेश्वरं कृपानिधिं भूर्भुवस्व श्रीमन्महागणाधिपते नमः आसन भावे पुष्प आसनं समर्पयामि तमे थाळीમાં પધરાવો તમે અહીંયા देवादिपितृवन्दनम् आसन भावे पुष्प आसनं समर्पयामि भगवन्तो गजानन स्नानशालायै विभाजनं द्विविधानं सम्पादयामि गणपति बाप्पा ऊपर 4 चमचे पानी करो ओम हम देवादिनं पादे जलं समर्पयामि हस्तोर्घ्य जलं समर्पयामि मुखमले आचमनीयं समर्पयामि शुद्धोदकस्नानं समर्पयामि एवं प्रेतात्मनं
ओम हम पयोदधीकृतं सेवा मधुसा शर्करायुक्तं पञ्चामृतं यानीतं स्नानार्थं प्रतिगृह्यतां भूर्भुवस्व श्रीं महागणाधिपति नमः पयस्नानं समर्पयामि दधिस्नानं समर्पयामि शर्करास्नानं समर्पयामि मधुस्नानं समर्पयामि एवं प्रियतात्मनं स्मृत्यारार्थि दधिस्नानं विधित पञ्चामृत स्नानं समर्पयामि देवगत्यं च स्नानार्थे शुद्धोदकस्नानं समर्पयामि शुद्ध आचमनीयजलं समर्पयामि देवं प्रियतात्मनम् अभिषेकार्थे गन्धपुष्पैः सम्पूज्यतं महाभगवन्यागतदेवम् अनेन देवादित्यवन्दनं समुच्चारार्थं प्रतिगुणां सम्पादयामि पाणिनिः अनेन कृतेन भगवन्तो गजानन गणपति